हरे कृष्णा। श्रीमद् भागवत गीता अध्याय 14 प्रकृति के तीन गुण। श्री भगवान उवाच, परम भूय प्रवक्षामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परम सिद्धिमितो गतः इदं ज्ञानम् उपाश्रित्य मम साधर्म्यमागतः सर्गेऽपि नोपजायन्ते प्रलयेनाभ्यथन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेया मूर्तयः सम्भवन्ति या तासां ब्रह्मा महद्योनिरहं बीजप्रदः पिता सत्त्वं रजस्तम इति गुणः प्रकृतिसम्भवा निबध्नन्ति महाबाहो देहे देहि नमव्ययम् तत्र सत्त्वं निमलत्वात् प्रकाशकामनामयं सुखसङ्गेन बध्नानि बध्नाति ज्ञानसङ्गेन चानघ रजो रागात्मकं विद्धि तृष्णसङ्गः समुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनं तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत सत्त्वं सुखे सञ्चयति रजः कर्माणि भारत ज्ञानमावृत्य तु तमः प्रमादे सञ्जयत्तु त रजस्तमच्छ विभूय सत्त्वं भवति भारत रजः सत्त्वं तमच्छैव तमः सत्त्वं रजस्तथा सर्वद्वारेषु देहेस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणामाशमः स्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तत्तोत्तमाविदं लोकान्नमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गेषु जायते तथा प्रालीनस्तमसि मूढयोनिषु जायते कर्माणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतु ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसः जघन्यगुणवृत्तिष्ठा अधो गच्छन्ति तापसः नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वित्ति मद्भावं सोऽधिगच्छति गुणानेतानतित्यद्रिन्देहि देहसमुद्भवान् जन्ममृत्युजरादुःखैर्विमुक्तो मृतमश्नुते। श्री अर्जुन उवाच, कैर्लिङ्गे स्त्रिन्गुणानेतानतीतो भवति प्रभो किमाचारः कथं चैतन् स्त्रिन्गुणानातिवर्तते। श्रीभगवानुवाच, प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि संप्रवृत्तानि न निवृत्तानि कांक्षति
उदासीनावदासीनो गुणैर्यो न विचल्यते गुणावर्तन्त इत्येवं यो वत्तिष्ठति निङ्गते समदुःख सुख स्वस्थः समलोष्टास्म कञ्चनः तुल्य प्रिया प्रियो धीरः तुल्य निन्दात्मसन्तुष्टि मानपमानयोस्तुल्यस्तुल्यो मित्रारिपक्षयोः सर्वरम्भ परित्यागी गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते स गुणान् समतीत्ये तान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च हरे कृष्ण।